अगजाननं पद्मार्कं गजाननं भक्तानाम् एकदन्तम् उपास्महे। गुरु ब्रह्मा गुरु विष्णु गुरु ब्रह्म तस्मै श्री गुरुवे नमः। या ब्रह्मा चन्द्र पृथ्वी देवै सदा पूजिता सुमं वदु सरस्वती भगवती निशेषराजपः सर्वत्र समाकारे परब्रह्म स्वरूपिणे वासरापीठे सरस्वती नमोस्तुते। अन्नपूर्णे सदापूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यनित्यं भूतनाथ सदानंद सर्वभूतदयापर रक्ष रक्ष महाबाहो शास्त्रे दिव्य नमो नमः। ओम ह्रीं हरे रुद्राय रुद्राय रुद्रसमृद्धवाहनाय महाशास्त्रे नमः। भूतनाथाय विद्महे भूतपुत्राय धीमहि तन्नो धर्मशास्त्रः प्रचोदयात्। मनोजवं मातुल्यवेगं जितेन्द्रियं बुद्धिमतं वरिष्ठं वातात्मजं वाननीतं श्रीरामदूतं शिरसा नमामि। स्वामी ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः श्रीमन्महागणाधिपतये नमः। ओम प्रणो देवी सरस्वती वाजेभिर्वाजनीवते धीना अमित्रयमवतु। ओम श्री महासरस्वती नमः। गुरुवे सर्वलोकानां विजये भवरोगिणां निधये सर्वविज्ञानं श्री दक्षिणामूर्तये नमः। ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिं आधारं सर्वविज्ञानं श्री हयग्रीवं उपास्महे। नारायण समारम्भं शङ्कराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तं वन्दे गुरुपरम्पराम् अस्मत् श्री गुरुभ्यो नमः। हरिः ओम्। ओम यः फलवीर्या फला पुष्पया च विष्णुनि तस्मै स्थानं इति फलोदकेन समर्पयामि। फलं पुत्रपौत्रप्रवृद्धं यस्मात् तस्मात् फलः फलदानकल्पोक्तसम्पूर्ण सकलफल अवाप्तिरस्तु। दक्षिणा पूर्वक अमृत फलं श्री हरिहरपुत्र अय्यप्प स्वामी पूजार्थं काम्यमहं नमस्तुभ्यं संप्रदते नमः। ओम यस्मात् तस्मात् फलः मे फलदानकल्पोक्त सम्पूर्ण सकलफल अवाप्तिरस्तु। श्री हरिहरपुत्र स्वामी संकल्पते यावत् पूजां दिग्विजयोस्तु। ओम अखण्डमण्डलाकारं व्याप्तमेन चराचरं दत्तं दर्शयामि तस्मै श्रीगुरुवे नमः। शिवनामरूपाभ्यां या देवी सर्वमङ्गला लाभस्तेषं जयस्तेषं बुधस्तेषं पराभवः येषां निवर्त्यमो हृदयस्थो जनार्दन। यत्र यो कृष्ण कृष्ण यत्र वर्धोदनन्दनः तत्र श्रीजयद्भुतिर्वाणि त्रिमयं ब्रह्मस्वरूपे मदयमव्याख्येत महेश्वरः सायं ध्याये सदा विष्णु त्रिमूर्तिर्जनिवाकरः आञ्जनेयं महावीरं ब्रह्मेश्वरस्वात्मकं तरुणकृपमुसन्दं रामदूतं प्रणमाम्यहं। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम राम रामने। ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं गौरवं मुक्तमुक्षीमामुद अन्नपूर्णे सदापूर्णे शङ्कर प्राणवल्लभे ज्ञानवैराग्यशिष्य ब्रह्मचर्य जय पार्वती महाराज पार्वती देवी पिता देवो महेश्वर बान्धवस्य भक्ता च सुदेशो भुवनत्रयम् आदित्याय सोमाय मंगलाय बुधाय च कृष्णकृष्णवच्च राघवे केतवे नमः। पूज्याय राघवेन्द्राय सच्चर्मरताय च भजतां कल्पवृक्षाय नमतां कामधेनवे सदा निम्बवृक्षस्य मूलादिवसत्सहस्रं नमामि स्वरं सद्गुरुं साईनाथं। सकलदेवता प्रार्थना पूर्वक नमस्कारं समर्पयामि। आपदामहर्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। यस्य नामरूपाभ्यां या देवी सर्वमङ्गला देव संसारनाथं सर्वदोषमङ्गलं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नमोऽस्तुते। महेश्वराभ्यो नमः। ओम वाणी गंगकर्णाभ्यो नमः। ओम अरुन्धतिवशिष्ठाभ्यो नमः। ओम शशिवन्द्राभ्यो नमः। ओम अष्टदिक्पालदेवताभ्यो नमः। ओम आदित्यनवग्रहदेवताभ्यो नमः। ओम मातापितृचरणकमलेभ्यो नमः। ओम कुलदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। वासुदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। सर्वेभ्यो सिद्धेभ्यो नमः। एतत् कर्मप्रदानसे ब्रह्मदास्ते नमो नमः। ओम देवीं वाचमञ्च देवास्तां विश्वलोकः असो वदन्त स्थानो मन्द्रे प्रशस्तदायितो अयं मुहूर्तः। अनुकूलता फलसिद्ध्यस्तु। ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्ते राष्ट्रं धारयतां ध्रुवं तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीं ते श्रीतं स्मरामि। आगमार्थं च देवानां गमनार्थं च राक्षसं गुरुघण्टावं तत् देवताह्वानलाञ्चं दीपं ज्योतिर्ब्रह्म दीपं ज्योतिर्जनार्दन सर्वपापहरे नित्यं दीपराज नमोऽस्तु ते। दीपदेव महादेवी शुभं भवतु मे सदा यावत् समाप्ति स्व तावत् प्रज्वलसुस्थिरा दीपाराधनं च करिष्ये। दीपाराधन प्रियने శరణమయ్యప్ప శరణమయ్యప్ప. దీపానికి రెండు అక్షంతలు ఒక పుష్పం పెట్టండి. दीपस्य राधवेदो भस्मं निर्मितं मम वसुगस्य मह्यमहवाजीवनज्योतिषा ज्योतिष्परं द्वासादयामि ज्योतिकृतं द्वासादयामि ज्योतिर्मिदं द्वासादयामि अरुणा भवन्तीं द्वासादयामि ज्वलन्तीं द्वासादयामि रोचनं द्वासादयामि बृहज्योतिषं द्वासादयामि मनोजं श्रीयाजाधवेद कामस्वं जगद अभिप्रतिज्ञायायि श्रियानप्रपादया बोधिब्रह्मरूपेण सर्वदा विशेषं स्थिता तस्मां स्थापयामि च हस्तज्ञामुपकरो दीपाराधनं च करिष्ये। గురుస్వామి పెట్టుకోండి అటువైపు. స్వామి దీపారాధన ప్రియనే మలిగాయపురం మాతావే జ్యోతి స్వరూపనే జ్యోతి స్వరూపనే మకర జ్యోతి శబరిగిరి వాసనే ఓం శ్రీ స్వామి సద్గురునాథనే అన్యమూల మహాగణపతి భగవాని ఆదిమూల మహాగణపతి భగవాని ఓం శ్రీ స్వామి హరిహర సుతనే ఆపద్బాంధవనే ఆశ్రితవత్సరణే ప్రియాంగో అయ్యవే கரிடம் குன்றே பெரியான வட்டமே சிறியான வட்டமே 18ஆம் படியே 18ஆம் படி கணபதியே ருத்ர ரட்சகனே சர்வரோக மந்திரமூர்த்தியே ருத்ர ரட்சகனே கற்பூர ஜோதியே జ్యోతి. ఇంకో ప్లేట్ ఉందండి. హలో केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः। अनिरुद्धाय पुरुषोत्तमाय मच्युतनं जनार्दनं हरे नमः। శ్రీకృష్ణాయ శ్రీకృష్ణ పరబ్రహ్మణే నమో నమః. ఉత్తిష్టంతో అక్షింతలు వాసన చూసుకుని వెనక ఇస్తారు. ఓం ఇతే భూమి భాగరాహ ఇతే శమిరోధన బ్రహ్మకర్మ సమారభే. ఓం భూం స్వాహ ఓం సత్యం ఓం తత్సత్ విదుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. ఓం అపో జ్యోతిరం ఇది ఓం దేవీం గాయత్రీ ఛందః ఇది ప్రాణాయామ జపే వినియోగః. मम उपाते दुर्दक्षदौरस्य परमेश्वर विद्यस्य परमेश्वर विद्यर्थं शुभे शोभनमूर्ते श्री महाविष्णुराज्ञया प्रवर्तमानस्य ब्राह्मणः पितेर्वार्थे श्वेतराकल्पे वैवस्वतमन्वन्तरे प्रथमपदे जम्बूद्वीपे भारतवर्षे मध्यखण्डे मीनो दक्षिणदिग्भागे श्रीशैलस्य वायुप्रदेशे कृष्णा गोदावरी मध्यदेशे। वसति गृहे सोमन गृहे समस्त देवता ब्राह्मण हरिहर चंद्र अस्मिन् वर्तमान व्यावहारिक चान्द्रवैनानसे क्रोधिनां संवत्सरे दक्षिणायने शुक्लपक्षे चतुर्दश्या तिथौ वासरावासरस्तु बृहस्पतिवासरे शुभनक्षत्रे शुभयोगे शुभकरणे एवं विशेष विशिष्टायां शुभतिथौ श्रीमान् श्रीमतः गोत्रोद्भवस्य गोत्रोद्भवाय शनिषट्ल गोत्रोद्भवस्य राजेंद्र प्रसाद नामधेयस्य बालमणि नाम्याः चंद्रशेखर नामधेयस्य कीर्ति नाम्याः मयूखा नाम्याः विवान नामधेयस्य मम अस्माकं सहकुटुम्बानां क्षेम स्थैर्य धैर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काम्यमोक्ष चतुर्विध पुरुषार्थ फल सिद्ध्यर्थं मम सकल कार्याणि निर्विघ्नेन अवाप्यर्थं ये ग्रहाः सकल दोष पीडा बाधा निवारणार्थं परदृष्टि शत्रुपीडा निवारणार्थं उन्नत विद्या व्यापार वाणिज्य उद्योग अभिरुच्यर्थं समस्त दुरितोप शान्त्यर्थं सर्व अभीष्ट सिद्ध्यर्थं सकल देवता अनुग्रहत फल सिद्ध्यर्थं अनया पूजया श्री सिद्धि बुद्धि समेत वरसिद्धि विनायक स्वामी श्री वल्ली देवसेना समेत सुब्रह्मण्य स्वामी श्री पूर्ण पुष्कलांबा समेत धर्मशास्त्र देवता मुद्दिश्य श्री हरिहरपुत्र अय्यप्प स्वामी देवता प्रीत्यर्थं आवाहित सर्वेभ्यो देवेभ्यः मा संभवति द्रव्यैः संभवति पदार्थैः संभवति अनया संभवता नियमेन संभवता विधानेन संभवता प्रकारेण यावत् शक्ति ध्यान आवाहनादि षोडशोपचारचयित सायंकाल पूज्यां च अहं करिष्ये। कलशाराधनं च करिष्ये। कलशगन्धपुष्पाक्षरभ्यस्य अस्मिन् कलशतीर्थे सप्तकोटिमहातीर्थान् आवाहयामि। कलशेषु धावते पवित्रे परिशक्यते पुत्रे यज्ञेषु वर्तते मापो वा इदं मन्त्रविश्वाभूतान्यपः प्राणमापः पशवान्नपमृतमप सम्प्राणपविरणपो सर्वाणपो ज्योतिष्यापो सत्यमापो सर्वदेव आपो भुर्भुस्वरापो गङ्गे चमुने चैव सरस्वते नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। कावेरी तुङ्गभद्रा च कृष्णवेण्या च गौतमी भागीरथी विख्याता पञ्चगङ्गा प्रकीर्तिता। आयान्तदेव पूजार्थं कृत्यक्षयकर्मं कलशोदकेन पूजा द्रव्याणि सम्प्रोक्ष्यः। पूजास्थले सम्प्रोक्ष्यः। ॐ पूजास्थलेन सम्प्रोक्ष्य आरोग्ये प्रशाप्यतं श्री हरिद्रव्यमगणपति पूजां च करिष्ये। ॐ वरदं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। श्रीब्रह्माय जलं समर्पयामि आवाहयामि परिवारसहितैः आवाहयामि आसनं समर्पयामि अवटकचित हेमसिंहासनं समर्पयामि श्रीमन्महागणपतये नमः पादयोः पाद्यं समर्पयामि। नरेन्द्र स्वामी पाद्यं समर्पयामि महागणाधिपतये नमः अर्घ्यं समर्पयामि महागणाधिपतये नमः आचमनीयं समर्पयामि महागणाधिपतये नमः स्नानं समर्पयामि। ओम ओम भूर्भुवस्सुः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम आपो इष्टामयो भोस्तानो भुजेन। चक्षसि योऽस्य मतमोरसः तस्य भायते शरीरमात्रः तस्मा अरङ्गमवस्य क्षयतन्वत आपोजनेदाचन श्रीमन्महागणाधिपतये नमः। शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानानन्तरं शुद्ध आचमनीयं समर्पयामि। अभिवस्त्रासवासनानुचन्दुयमनः अभिचन्द्रावर्तवेणो हिरण्यभ्यर्थिनो देवसमः श्रीमन्महागणाधिपतये नमः। नूतनवस्त्रयुग्मं समर्पयामि। वस्त्रार्थम् अक्षतान् समर्पयामि। यज्ञोपवीतं कर्म पवित्रं प्रजापते यत् सदं पुरस्तात् आयुष्यमग्र्यमत्सब्रह्मज्ञोपवीतं श्रीमन्महागणाधिपतये नमः। नूतनयज्ञोपवीतं समर्पयामि। यज्ञोपवीतार्थम् अक्षतान् समर्पयामि। गतद्वारां दुरादर्शां नित्यभिष्टां करीषिणीम् ईश्वरीकं सर्वभूतानां कामयोः परेश्रीं श्रीमन्महागणाधिपतये नमः। दिव्यगन्धान् धारयामि। गन्धस्य परे अलङ्कारार्थं हरिद्राचं कुङ्कुमं विलेपयामि। आयने परायणे दुर्वारोहन्तपुष्पिणि भद्रासुपण्डलिकानि समुद्रस्य गृहायणे श्रीमन्महागणाधिपतये नमः। अलङ्कारार्थम् आवरणार्थम् अक्षतान् समर्पयामि। पुष्पमालान् समर्पयामि। पुष्पैः पूजयामि। श्रीमन्महागणाधिपतये नमः। नारायण समर्पयामि। श्रीमन्महागणाधिपतये नमः। धूपमाघ्रापयामि। अपर धूपम् ॐ दशाङ्गङ्गकुलमिदं सुगन्धं सुमनोहरं महोजसन्नमस्तुभ्यं गृहाणवर्धो भव धूपमाघ्रापयामि। ॐ वनस्पतिरसैः द्रव्यैः नागत्य संयुतं आश्रयं सर्वदेवानां धूपोऽयं प्रतिगृह्यतां श्रीमन्महागणाधिपतये नमः। धूपमाघ्रापयामि। साक्षात् प्रत्यक्षदीपं दर्शयामि। साज्यं संयुक्तं वाहिनीना योजितं प्रेम गृहाण मङ्गलदेश ईशपुत्रमोस्तुते। साक्षात् प्रत्यक्षदीपं दर्शयामि। धूपदीपानन्तरं आचमनीयं समर्पयामि। ॐ भूर्भुवस्सुवः ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि ऋतं वर्तेन परिषिञ्चामि। अमृतमस्तु अमृतवस्त्रदामसे श्रीमन्महागणाधिपतये नमः। अवसरनैवेद्यं निवेदयामि। अवसरार्थं गुडोपद्वयं निवेदयामि। ॐ प्राणाय स्वाहा ॐ देवाय स्वाहा ॐ समर्पयामि। हस्तौ प्रक्षालयामि। पादौ प्रक्षालयामि। उत्तरापोषं समर्पयामि। मुक्ताचरण समायुक्तं ताम्बूलं प्रतिगृह्यताम्। ताम्बूलं प्रतिगृह्यतां श्रीमन्महागणाधिपतये नमः। सुवर्ण दक्षिण ताम्बूलं समर्पयामि। दर्शयामि। ॐ अघोरेभ्यो घोरघोरेभ्यो घोरघोरेभ्यः सर्वेभ्यो सर्वसर्वेभ्यो सर्वेभ्यो नमस्ते अस्तु रुद्रकेभ्यः वेदाहमेदं पुरुषं महन्तं आदित्यवर्णं तमसस्तपारे सर्वाणि रूपाणि उच्यते दीर्याः नामानि कृत्वा अभ्यवरुन्धास्ते। श्रीमन्महागणाधिपतये नमः। आनन्दकर्पूरनीराजनं दर्शयामि। नीराजनानन्तरं शुद्धाचमनीयं समर्पयामि। नमस्करोमि। जय बोलो गणेश महाराज की जय। बोलो गणेश महाराज की। कन्नमूल महागणपति भगवाने आदिमूल महागणपति भगवाने ओम श्री स्वामी शरणमय्यप्पा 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 शरणमय्यप्पा। ओम आदौ निर्विघ्नेन प्रसमापितं श्री विघ्नं पूजयामि। लोकमात्रे मातृदेवी ग्रन्थिं पूजयामि। सर्वजनन्ये चतुर्थग्रन्थिं पूजयामि। महालक्ष्मी नमः पञ्चमग्रन्थिं पूजयामि। क्षीरामृतने नमः षष्ठमग्रन्थिं पूजयामि। ओम विरूपाक्षाय नमः सप्तमग्रन्थिं पूजयामि। ओम चन्द्रसहोदर्ये नमः अष्टमग्रन्थिं पूजयामि। हरिवल्लभाय नमः ग्रन्थिं पूजयामि। भद्रामि दर्शनास्ते नवसोत्तमप्रदं पुत्रपौत्राभिवृद्धिं च मुख्यं देहि मुहूर्तस्तु। అభిషేకం చేసి వెళ్దాం. गणाधिपतये नमः। अद्य पूर्वोक्तैवञ्जनविशेष विशिष्टायाम् अस्यां श्रीपमण्डले सुमुखे श्री महागणपतिमावाहयामि स्थापयामि पूजयामि। आवाहयामि आवाहितवो सर्वेभ्य देवेभ्यो नमः। ओम अद्य गुरोक्तैवञ्जनविशेष विशिष्टायाम् अस्यां शुभतिथौ श्री परमेश्वरप्रीत्यर्थं अस्मिन् चित्रपटे दीपमण्डले कलशे सुमुखे श्री महागणपतिमावाहयामि स्थापयामि पूजयामि। आवाहितो भव, अवकुण्ठितो भव, सुप्रीतो भव, सुप्रसन्नो भव, सुमुखो भव, वरदो भव, स्थिरो भव, स्थिरासनं कुरु। स्वामिन् सर्वजगन्नाथ यावत् पूजावसानकं तावत् त्वं प्रीतिभावेन चित्रपटेऽस्मिन् सन्निधिं कुरु। षोडशैतानि नामानि पठे शृणुयादपि विद्यारम्भे प्रवेशे तदा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्तरजायते। भवसतितवापज्ञानचक्षणविज्ञातकर्मस्वन्तं विघ्नराजमहं भजे। एकदन्तं शूर्पकर्णं गजवक्त्रं चतुर्भुजं पादाङ्कुशधरं ध्यायेत् विघ्ननायकं। ध्यायेत् गजाननं देवं सप्तकाञ्चनसमीपं चतुर्भुजं महाकायं सर्वाभरणभूषितं श्रीमन्महागणाधिपतये नमः। ध्यायामि, ध्यानं समर्पयामि। ओम अत्रागच्छ जगद्वन्द्य सर्वराजातिदेश्वर अनाथनाथ सर्वज्ञ आवाहयामि परिवारसहितैः आवाहयामि। गौरीपुत्रमस्तभ्यं शङ्करप्रीणधर भक्ताभाग्यं मयर्थं गृहान्तर्दानः श्रीमन्महागणाधिपतये नमः। पादयोः पाद्यं समर्पयामि। गजवक्त्रमस्तभ्यं सर्वाभीष्टप्रदायक भक्ताभाग्यं मयर्थं गृहान्तर्दानः श्रीमन्महागणाधिपतये नमः। हस्तयोः अर्घ्यं समर्पयामि। अनाथनाथ सर्वज्ञ गीर्वाणवरपूजित गृहाण आचमनया तुभ्यं दत्तं मया प्रभो श्रीमन्महागणाधिपतये नमः। मुखे आचमनीयं समर्पयामि। दधिक्षीरसमायुक्तं मध्याख्येन समन्वितं मधुवर्गं गृहाणितं गणाधीश नमोऽस्तुते श्रीमन्महागणाधिपतये नमः। मधुवर्गं समर्पयामि। स्नानं पञ्चामृतैर्देव गृहाणगणनायक अनाथ सर्वज्ञ गीर्वाणगणपूजित श्रीमन्महागणाधिपतये नमः। शुद्धोदकस्नानं समर्पयामि। शुद्धस्नान अनन्तरं शुद्ध आचमनीयं समर्पयामि। गङ्गाधरतीर्थेभ्यः रक्तश्रीदेवं सुप्रदं लम्बोदरः श्रीमन्महागणाधिपतये नमः। वस्त्रैकं समर्पयामि। वस्त्रार्थम् अक्षतां समर्पयामि। राजतं ब्रह्मसूत्रं च काञ्चनसूत्रैकं गृहान् सर्वधर्मज्ञ भक्तानाम् इष्टदायक श्रीमन्महागणाधिपतये नमः। यज्ञोपवीतं समर्पयामि। यज्ञोपवीतार्थम् अक्षतां समर्पयामि। चन्दनागरकर्पूरकस्तूरिकुङ्कुमान्वितं विलेपनं सर्वश्रेष्ठपीठ्यर्थं प्रतिगृह्यताम् श्रीमन्महागणाधिपतये नमः। दिव्यश्रीचन्दनं समर्पयामि। दन्तस्य परे अलङ्कारार्थं हरिद्राचूर्णकुङ्कुमान् विलेपयामि। शम्भुपुत्रनमोऽस्तुते श्रीमन्महागणाधिपतये नमः। अलङ्कारार्थम् आभरणार्थम् अक्षतान् समर्पयामि। सुगन्धानि च पुष्पाणि जाजिकुन्दमुखानि च पुष्पैः पूजयामि। ओम सुमुखाय नमः पूजयामि। ओम एकदन्ताय नमः पूजयामि। ओम कपिलाय नमः पूजयामि। ओम गजकनिकाय नमः पूजयामि। ओम लम्बोदराय नमः कटिं पूजयामि। ओम विकटाय नमः गुह्यां पूजयामि। ओम विघ्नराजाय नमः नाभिं पूजयामि। ओम धूमकेतवे नमः उदरं पूजयामि। ओम गणाध्यक्षाय नमः वक्षस्थलं पूजयामि। बालचन्द्राय नमः ललाटं पूजयामि। ओम गजाननाय नमः हृदयं पूजयामि। ओम वक्रतुण्डाय नमः पार्श्वं पूजयामि। हेरम्बाय नमः स्तनं पूजयामि। स्कन्दपुरुषाय नमः नेत्रं पूजयामि। गुहाग्रयाय नमः बाहुं पूजयामि। गणाधिपाय नमः मुखान् पूजयामि। स्थूलकण्ठाय नमः कण्ठान् पूजयामि। पाशहस्ताय नमः हस्तान् पूजयामि। गौरीपुत्राय नमः नासिकान् पूजयामि। गजदन्ताय नमः चबुकं पूजयामि। वटवे नमः औष्ठं पूजयामि। सुराग्रयाय नमः कण्ठस्थं पूजयामि। प्रसन्नाग्रयाय नमः यक्रां पूजयामि। चतुर्भुजाय नमः कवचां पूजयामि। विनायकाय नमः शिरः पूजयामि। पूजमानं दन्तान् पूजयामि। सर्वेश्वराय नमः सर्वाण्यङ्गानि पूजयामि। ओम गजाननाय नमः। गणाध्यक्षाय नमः। विघ्नराजाय। सुमुखेन बुद्धिनं सुप्रदीपेन सुनिदेव सुराध्यक्षेण सुरारिक्षेण महागणपते महाज्ञाय महागणे महाबलेन नमः प्रमुदाय पदमय नमः राज्ञे नमः विश्वनेत्रे नमः श्रीपदे नमः संघाय नमः आशीर्वचने शिव प्रेम श्रीकृष्णाय नमः शाश्वताय भवाय गुरोदेव भवात्मजे पुराण पुरुषेण पुष्टेन मत नमः स्वामी कृपाय नमः सर्वाय नमः सर्वोपन्यासं सर्वगत्रे नमः सर्वनेत्रे नमः सर्वसिद्धिप्रदाय नमः सर्वसिद्ध्यं शान्ताय नमः परदिनजनाय प्रवीणं कुमारगुरुं अक्षोभ्यं सदाशिवाय नमः प्रणोदय नमः प्रिय नमः कान्तिमते नमः धृतिमते नमः कामिने नमः कवितकल्पने मोदो महोदय मोदो कडाय महावीर मन्त्रे विष्णु भक्तहिताय मजिदं नमः गायनं जने लक्ष्मीं सेवितं गंगा सदं गणाधीशं धम्पे निनन्दाय नमः वनवे नमः अभीष्टवरदाय नमः दोषितं नमः श्लोक्षद्वाय नमः अग्रगण्यं अग्रगम्ये मप्तेन्द्र नमः भावगम्यं मङ्गलप्रदं व्यक्ताय नमः अपराधपराधि नमः सच्चरे नमः सखे नमः सर्वसामान्य महेशाय नमः दिव्यांगन वर्गीकरण समस्त देवता नमः ब्रह्मचारिणे नमः ब्रह्मरूपिणे ब्रह्म विद्याधराय नमः तिष्ठवे सरिष्ठवे तदोचिताय नमः विघ्नादिकारणाय विश्वरक्षाकृतं कल्याण गुरुवे नमः उन्मत्तविषय फलदिते नमः समस्त जगदाधाराय नमः सर्वैश्वर्यप्रदाय नमः अग्रादिचित् प्रभे नमः ओम श्री विघ्नेश्वराय नमः नानाविध ब्रह्मपत्र पुष्पाणि समर्पयामि सर्वं श्री परमेश्वरार्पणमस्तु। ओम ह्रीं क्रीं श्रीं क्लीं हं गं गं गणपदेवं सर्वधर्मेस्मै स्वाहा। ओम ह्रीं श्रीं क्लीं क्लौं गं गणपदेवं सर्वधर्मेस्मै स्वाहा। ओम ह्रीं श्रीं क्लीं क्लौं गं गणपदेवं सर्वधर्मेस्मै स्वाहा। श्रीमहागणाधिपतये नमः नानाविध ब्रह्मपत्र पुष्पाणि समर्पयामि अगरधूपम्। आग्रयं सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। श्रीमन्महागणाधिपतये नमः धूपमाघ्रापयामि। मङ्गलदेवः ईशमन्त्रमोऽस्ते साक्षात् शरीरं दर्शयामि। धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि। धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि। नैवेद्यं निवेदयामि। ओम तत्सत् इति भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ऋतं मर्त्ये परिणयामि। अमृतवस्तु अमृतवस्तु श्रीमन्महागणाधिपतये नमः अवसरं निवेदयामि। अवसरार्थं नारिकेलखण्डद्वयं कदलीफलं हरिद्रवणं निवेदयामि। ओम ब्रह्मणे स्वाहा। मध्ये मध्ये अमृतपानीयं समर्पयामि। हस्तौ प्रक्षालयामि, पादौ प्रक्षालयामि, शुद्ध आचमनीयं समर्पयामि। पूगीफले च कर्पूरै नागवल्लीकलितं मुक्तश्रीमन्महागणाधिपतये नमः सुवर्णदक्षिणताम्बूलं समर्पयामि। दिव्यपर्णकर्पूरनीराजनं दर्शयामि। अघोरेभ्यो घोरघोरेभ्यो घोरघोरेभ्यः सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते अष्टरुद्ररूपेभ्यः। एताभमेनं पुरुषं महन्तं आदित्यवर्णं तमसस्तुबाणे सर्वाणि रूपाणि विचित्य नामात्कृत्य विवदन्दास्ते सम्राजन्य विराजन्याभिश्रेर्याचनो प्रिये लक्ष्मीनाथस्य मुखेदया मातरं सुदामसीरन्तं श्रीरस्तु सन्मङ्गलानि भवन्तु। नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु। ओम श्रीमन्महागणाधिपतये नमः दिव्यपरमनकर्पूरनीराजनं दर्शयामि। नीराजनन्तरं शुद्ध आचमनीयं समर्पयामि। नमस्करोमि। नमो महागणपति भगवाने। आदिमूल महागणपति भगवाने। घोरहार्थ प्रियवे। ओम श्री स्वामी। आदौ नैवेद्यं परमात्मर्थं श्री सुब्रह्मण्येश्वर स्वामी पूजनं च करिष्ये। कलशे सुमुखे श्री वल्ली देवसेन समेत श्री सुब्रह्मण्येश्वर स्वामी आवाहयामि, स्थापयामि, पूजयामि। ओम श्री सुब्रह्मण्येश्वर स्वामी। सुमुखो भव वर्गो भव स्थिरो भव स्थिरासनं कुरु। स्वामिन् सर्व जगन्नाथ यवत्पूजमासान गन्धवत्पुष्पैर्वायेन चित्रपटेऽस्मिन् सन्निधिं कुरु। श्री वल्ली देवसेन समेत श्री सुब्रह्मण्येश्वर स्वामिने नमः। ॐ शक्तिहस्तं विरूपाक्षं शिखवाहनं शिलानन्दं गौरीकं भावयेकुकुटं स्कन्दं षण्मुखं तेजं शिवतेजं दिशभुजं उमां शक्तिहस्तं कार्तिकेयं नमाम्यहं। षडानुरोधवासमागतं सत्यन्तगमनिश्चैक्षार्यः भीदाय मह्यं गिरिरात्रं च हिरण्यवर्णस्तमयं पुनोच चिरन्तरवतः शुच्या प्रणवां षट्पदः करोति देवसेनेशः शिवानामृतसोति सः। वेल्वेल् मुरुगनुक्कु पट्रवेल् मुरुगनुक्कु स्कन्दवेल् मुरुगनुक्कु वेल् मुरुगनुक्कु ஞானவேல் முருகனுக்கு சித்தவேல் முருகனுக்கு ஓம் சக்ரம் சிகவாஹனம் த்ரீநயனம் சித்ராம் பலரங்கதம் சக்தம் வஜ்ரமசம் திசலம் அபயம் கேடும் தனசேகரகம் பாசாம் குக்குடமம் சஞ்சிவர்தம் அஸ்ஸை தியானம் ததா ஜயதி சிரிதம் சிவசரஸ்கந்தம் சுராராதிதம் ஸ்ரீ வள்ளி தேவசேன சமேத ஸ்ரீ சுப்பிரமணியேஸ்வர சுவாமினே நமः. ஆவாஹயாமி ஆசனம் சமர்ப்பயாமி. ஓம் ஸ்வச்சத சுந்தம் சீதம் பக்தி பாவசமம் पूजयामि मा पुत्राय मोरं पूजयामि बुद्धिआसनमेन कणे पूजयामि उहाय मा पूजयामि पूजयामि निरुमाय वनाभि पूजयामि लंबोदरमे मोदरं पूजयामि सुविशालाक्षिसं अक्षस्तरं पूजयामि सुपुत्राय नमः पार्श्व पूजयामि विमलाय वनालानं पूजयामि दया हृदय महोदय पूजयामि परमेश्वराय पार्श्व पूजयामि लोकधाराय नमः कर्णौ पूजयामि सनातनाय नमः स्तनौ पूजयामि नेत्राय नमः नेत्रे पूजयामि दिशद्बाहवे नमः पूजयामि दिशन्मुखेन मुखान् पूजयामि सिद्धिकण्ठसुताय कण्ठान् पूजयामि ज्ञानशक्तिकराय हस्तान् पूजयामि सुरासाय नमः पूजयामि चित्तवृन्दाय मुखं पूजयामि रोगनाशाय नमः पूजयामि भगवद्भवाय नमः पूजयामि गणेशपूजयाय नमः पूजयामि भक्ताय नमः पूजयामि कृपाय नमः औजान पूजयामि शिवोषिणं पूजयामि सुवर्णेमदन्तान् पूजयामि सुरसेनापतये नमः सर्वाण्यङ्गानि पूजयामि। ॐ नित्याकारं निखिलवरदं निर्मलं ब्रह्मदत्तं नित्यं देवै वर्जिततनुं निर्कल्पादियोगं नित्याख्यं तं निगमितुतं निर्गुणं देवदेवं नित्यं वन्दे मम गुरुं वरं निर्मलं कार्तिकेयम्। ॐ स्कन्दाय नमः ॐ गुहाय नमः ॐ षण्मुखाय नमः बाल्येन्द्रपरमाय नमः पिङ्गलाय नमः कृत्तिवासनमय सिकवाहनाय निशर्भुजाय निशर्गेत्राय शक्तिदाय कृष्णाय कृपञ्जनाय तारकासन संहाराय नमः लक्ष्योपलभवते नमः तन् महत्तन् महत्तन् भक्तवत्सलाय नमः वसुदाय शक्तिदाय नमः कुमाराय कौशलाय नमः सेनाय नमः अग्निये नमः वैशाखाय शङ्कराय सर्वगण सर्वसवण सनातनाय नमः शक्त्याय नमः अक्षोभ्येण परतिवृन्दनाय गङ्गासनं सुरसरिसौख्यं देवसेनापतिप्राज्ञाय नमः कृपाय वेणपचिन्मय कमलासन संस्थैर्वै कौन्याय त्रिवर्णाय सुमनोहराय नमः चतुर्वर्णाय पंचवर्णाय प्रजापते बृहस्पते अग्निगण भैरवसिंहगणपते नमः गौराय नमः शुभकराय नमः पुष्टं सर्वपदे पापकाय नमः आत्मभूमिनं चंबर शंकरात्मजाय विश्वाय नमः अमेय अपने नमते दोनिधनम अनामय परमेश्वर परब्रह्मणे वेदगर्भेण मुदाडुसुत्रपण्यन्यत्रय सरस्वतदाश्रीकांत नमः सुरग्निं लोकनाशनम आनन्दं सिकटे कृतकेतनाय नमः धवस्ते चंद्रवर्णाय नमः कलाधराय नमः मायाधराय नमः अभयं कैवल्याय नमः अनिश्वराय प्राणायाम परायण विरुद्धनंत्रवीग्रह रक्तपिंगलाय रायण प्रवेशते नमः नमः परब्रह्मणे नमः उषाकुपे कर्णपतिं कारणादिग्रहं श्याम कदराय सुब्रह्मण्याय गुहाय आश्रित वज्राय नमः ब्राह्मण प्रिय श्यामाय नमः सदादिग्रहं जहाकाय नमः हरिसाय नमः ब्राह्मण्य प्राणायाम बलिदेवसेने समेत श्री सुब्रह्मण्येश्वर स्वामी नमः नानाविध परमपत्र पुष्पाणि समर्पयामि। सर्वं श्री परमेश्वरार्पणमस्तु। श्री बलिदेवसेन समेत श्री सुब्रह्मण्येश्वर स्वामिने नमः। अगरधूपम् ॐ वनस्पतिरसे द्रव्ये धूपोऽयं प्रतिष्ठिताम्। श्री वल्ली देवसेन समेत श्री सुब्रह्मण्येश्वर स्वामिने नमः। धूपम् आघ्रापयामि। प्रियं गृहाणमङ्गलदेवेश त्रैलोक्यदेवरापहं भक्तादिकं प्रेक्षामि। प्रियोय परमात्मने ज्योतिर्नमोऽस्तुते। साक्षात् प्रत्यक्षदीपं दर्शयामि। धूपदीपानन्तरम् आचमनीयं समर्पयामि। नमस्करोमि। नैवेद्यम् हरिहरपुत्रसहस्रे नमः। दिव्यप्रबन्धकर्पूरनीराजनं दर्शयामि। नीराजनत्वं आचमनीयं समर्पयामि। नैवेद्यम् Hare